हरि ओम् नमः सर्वेभ्यः। अद्य श्रीमद्भगवद्गीतायाः षष्ठं दिनम्। अस्तु, अन्तिमः श्लोकः। यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुन्वन्ति दिव्यैः स्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनः यस्यान्तं न विदुः सुरासुरगणाः देवाय तस्मै नमः। देवाय तस्मै नमः। यं तथा ब्रह्मा वरुणेन्द्र रुद्रमरुतः दिव्यैः स्तवैः स्तुन्वन्ति यं सामगाः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं योगिनः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यस्यान्तं सुरासुरगणाः न विदुः। अत्र यं ब्रह्मा वरुणेन्द्र रुद्रमरुतः स्तुन्वन्ति दिव्यैः स्तवैः। अत्र ब्रह्मा इति पृथक् पदं, वरुणेन्द्र रुद्रमरुतः इत्यत्र द्वन्द्वसमासः। वरुणश्च इन्द्रश्च रुद्रश्च मरुच्च इति तत्र विग्रहवाक्यं। तत्र बहुवचने मरुतः इति भवति। यं ब्रह्मा वरुणेन्द्र रुद्रमरुतः स्तुन्वन्ति दिव्यैः स्तवैः। स्तवैः नाम स्तोत्रैः अथवा श्लोकैः तथा अर्थः भवति। स्तवो नाम स्तोत्रम्। दिव्यैः स्तोत्रैः एते देवाः तं स्तुन्वन्ति इति अर्थः। पुनः वेदैः तथा साङ्गपदक्रमोपनिषदैः सामगाः तं गायन्ति। अत्र साङ्गपदक्रमोपनिषदैः अत्र साङ्गेन पदेन क्रमेण उपनिषद्भिः सः देवः स्तूयते सामगैः इति तत्र अर्थः। पुनः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनः इत्यत्र ध्याने अवस्थितं मनः, ध्यानावस्थितं मनः। पुनः तद्गतं मनः, तद्गतं येन इत्यस्मिन् अर्थे तद्गतं मनः इति भवति। ध्यानावस्थितं च तद्गतं च इति ध्यानावस्थिततद्गतं मनः तेन इति ध्यानावस्थिततद्गतेन मनसा इति भवति। अत्र ध्यानावस्थित नाम ध्याने स्थितं मनः। अत्र ध्याने एव मग्नमस्ति सः तद्मनः इति अर्थः। पुनः तद्गतः, अत्र तन्नाम अत्र ब्रह्मा अथवा देवः तथा अर्थः भवति। तच्चिन्तया एव अस्ति इत्यस्मिन् अर्थे मनः, सर्वमपि मनः देवे एव अस्ति इत्यस्मिन् अर्थे तत्र तद्गत इति प्रयोगः भवति। अतः ध्याने अपि अस्ति, मनः देवे एव अस्ति इति अत्र अर्थः। ध्यानावस्थिततद्गतेन मनसा तादृशेन मनसा योगिनः तं देवं पश्यन्ति। योगिनः स्वध्यानबलात् पुनः तद्गतमनसा च तं देवं पश्यन्ति इति अर्थः। पुनः सुरासुरगणाः, सुराः असुराः, सुरासुराः तेषां गणाः सुरासुरगणाः ते गणाः न विदुः न विदन्ति न जानन्ति। किं न जानन्ति? यस्य अन्तं, यस्य नाम तस्य अन्तं, तस्य end of him or tasya antam na jananti surasura-ganaha. So devaya tasmai namaha. So I bow to that God. Punaha shlokaha. Yam brahma varunendra rudra marutaha stunvanti divyaihi stavaihi vedaihi sanga-pada krimopanishadaihi gayanti yam samagaha dhyanavasthita tadgatena manasa पश्यन्ति यं योगिनः यस्यान्तं न विदुः सुरासुरगणाः देवाय तस्मै नमः। अस्तु, एतेन अत्र गीतामाहात्म्यश्लोकाः समाप्यन्ते। एते श्लोकाः यदा अत्र गीताशास्त्रमिदं पुण्यम् इत्यस्मात् आरभ्य सर्वोपनिषदो गावो दुग्धा गोपालनन्दनः तावत्पर्यन्तम् अत्र गीतामाहात्म्यं
भवति। अनन्तरम् अन्ये श्लोकाः ध्यानश्लोकाः एव भवन्ति। वस्तुतः तत्र सम्प्रदाये यदा यदा गीतापठनं भवति तदा सर्वदा ध्यानश्लोकानां पारायणं तथा गीतामाहात्म्यश्लोकानां च पारायणं क्रियते इति सम्प्रदायः। Thank you all for watching this video online. If you want to join these live sessions and if you meet the prerequisites of this course, you can register using the link given in the description. If you have any queries or if you have any comments, you can drop in the comment section below. If you like this, please share this with your friends and others, and let us meet in the next session. Dhanyavadaha.